श्रीसूर्यसुप्रभातम् श्रीज्योतिर्भगवन् ब्रह्मन् प्रातः सन्ध्या प्रवर्तते उत्तिष्ठ मुनिशार्दूल कर्तव्यम् दैवमान्निकम् उत्तिष्ठोत्तिष्ठ श्रीज्योतिरुत्तिष्ठ करुषापः उत्तिष्ठ करुणारूप त्रैलोक्यम् मङ्गलम् कुरु श्रीदिव्यगात्रिजगदाम् बहुलार्थसौख्यसन्दायिनि श्रितजनामनसु स्वभाव मातः समस्तभुवनस्थितजन्मभाजाम् श्रीज्योतिरीशदयिते तव सुप्रभातम् तव सुप्रभातमखिलार्थिवाञ्छितपुत्रलोकरक्षसु जनानि सेवित क्रमयोगमिच्च भवरोगमारक क्षणिकापुरीनिलय सर्वरक्षक श्रीज्योतिरीश करुणाकर दीनबन्धो सन्तप्तलोकपरिपालन शक्तियुक्त त्वद्भक्तकष्टविनिवारणबद्धदीक्ष श्रेयो विधायक सदाम् तव सुप्रभातम् ॐ ज्योतिरोमिति सदा हृदये स्तुवन्ति ते द्वारिभक्तनिजयास्तव दासनार्थम् तिष्ठन्ति शान्तरसपूरितहृत्सरोजाः श्रीज्योतिरीश सततम् तव सुप्रभातम् त्वत्पादभक्तिभरितास्तव पादपद्मे स्वेषाम् शिरांसि विनिधाय विमुक्त्यवाप्यै तिष्ठन्ति नम्रशिरसः सदयम् प्रसीद श्रीज्योतिरीश सततम् तव सुप्रभातम् कर्पूरहारतिविधाय परासुरार्यः आयान्ति सत्वरपदास्तव सेवनार्थम् श्रीज्योतिरीश कुसुमानि करेषु धृत्वा तिष्ठन्ति भक्तिभरितास्तव सुप्रभातम् श्रीज्योतिरीश करुणालय भक्तलोकचिन्तामणे वितत दिव्यगुणालभार सुज्ञानदीपपरिमार्जित सर्वपाप सन्तर्पितार्थिविदधे तव सुप्रभातम् श्रीज्योतिराश्रमनिवास सुधीजनौघ संरक्षणम् सतत तत्परभावयुक्त त्वद्दिव्यपादकमलोदकपायिनस्ते भक्तास्थिताश्च गुणयन् तव सुप्रभातम् भक्तालि नित्यकृतगानरसम् निशम्य सन्तुष्टवान् भवसि सत्यमिदम् च वेत्तुम् भक्तादरा सुजनतल्लजवंश तत्र संस्तौति सद्गुरुविभो तव सुप्रभातम् ओमाग्निकुण्डनिचये शिखाम् निवेश्य तज्ज्वालने निरतजागृतियुक्तबुद्धिः सन्दृश्यसे किमिति संशयभक्तचेताः भक्तालिरस्ति भगवन् तव सुप्रभातम् दुष्टग्रहादिपरिपीडितमानवाणिः त्वद्दर्शनेन नितराम् सुखमेत्यलोके संस्तौति तावक गुणान् महनीयतेजः श्रीज्योतिरीश भगवन् तव सुप्रभातम् सम्पूर्णमोक्षपदविग्रहणाय योगि सङ्घाश्चरन्ति तव पादयुगम् स्मरन्तः काम्यार्थसिद्धिरत भक्तजनो भवन्तम् इन्दोर्दिने भजति तत्तव सुप्रभातम् ज्ञानैकवेद्यमनोत्तरयोगशालिन् त्वद्ध्यानरीतिमहिमानमनारदम् च ध्यायन् हृदा सुगुणसञ्चयमेति सम्यक् संवर्धते च भगवन् तव सुप्रभातम् निष्ठागरिष्ठमहिमालसिते मुखे च कान्तिम् निरीक्ष्य सम्भ्रमयुक्तचेताः योगीश संस्थितिकवेत्ति सुयोगभावम् उत्तिष्ठ पश्य सुकृतिम् तव सुप्रभातम् श्रीयोगिवर्य करुणाजलधे महात्मन् सुज्ञानिवन्दितपदाम्बुजयुग्मदेव श्रीज्योतिराश्रमनिवास भजन्ति भक्ताः स्वामिन् प्रसीद सहसा तव सुप्रभातम् संसारसागरतितीर्षुजनाः समेत्य सुज्ञानबोधसरणिम् भवतो लभन्ते काम्यार्थकाः सुजनसंहतिरप्यनन्तम् भाग्याधिकम् च लभते तव सुप्रभातम्
सुज्ञानरूपसु विशिक्षितयोगविद्यभक्ताभिमानसपयोरुहमित्रदेव वेदान्तसारबुधसेवितपादपद्म श्रीज्योतिरीश भगवन् तव सुप्रभातम् अज्ञानबीजहर सुन्दरयोगदूत सुज्ञानकान्तियुत निर्मलसुन्दराङ्ग तिष्ठत्यसौ सुजनसंहतिरत्र भक्त्या श्रीज्योतिरीश भगवन् तव सुप्रभातम् त्वत्पादधूलिमनिशम् स्वशिरस्सु धृत्वा भक्तास्तुवन्ति तव निर्मलदिव्यकीर्तिम् तेषामभीष्टकरणाय दयैकसिन्धो उत्तिष्ठ सद्गुणगणे तव सुप्रभातम् रम्याकृते विमलमानसभक्तपाल सन्मोक्षपद्धतिविदर्शक वै मुमुक्षोः श्रीज्योतिरीश करुणाकरचित्स्वरूप योगानुभाव सततम् तव सुप्रभातम् आदित्यशुभ्रकिरणानि सुपुल्लपद्मैः युक्तासु निर्मलजलैः सहिता सरस्यः राजन्ति पश्यत यथागतदर्शनेन हृष्टा प्रिया इव विभो तव सुप्रभातम् भोगश्च योगमनिशम् कुरुते त्रिलोके यागश्च योगमधिकम् सततम् करोति लोकेशपद्धतिरियम् विदधेति वक्तुम् उत्तिष्ठ सद्गुणनिधे तव सुप्रभातम् सम्पूर्णयोगमधिकम् तनुते जनानाम् ध्यात्वा सदा मनसि योगमहीनबुद्ध्या ध्यात्वा कथम् व्रजति तत्त्वमसीति लक्ष्यम् ज्ञातुम् जनोऽस्ति भगवन् तव सुप्रभातम् स्नानम् च कर्तुमिहते सुजलप्रपूर्णपात्राणि हस्तकमलेषु निधाय नार्यः तिष्ठन्ति चात्र तव पादयुगम् स्मरन्त्यः श्रीज्योतिरीश भगवन् तव सुप्रभातम् क्षीराभिषेककरणाय सुभक्तवर्याः क्षीरम् निधाय कमनीयघटेषु पूर्णम् तिष्ठन्ति संस्मृतिमहार्णवतारणैकज्ञानार्जनाय च विभो तव सुप्रभातम् मण्डलवर्णनम् यज्ञायो बीजमन्नामपहततिमिरम् चक्षुषा मञ्जनम् यत् द्वारम् यन्मुक्तिभाजाम् यदखिलभुवनज्योतिषामेकमोकः यद्वृष्ट्यम्भो निधानम् धरणिरससुधापानपात्रम् महद्यत् दिश्यादीशस्य भासाम् सततमविकलम् मङ्गलम् मण्डलम् वः वेळावर्धिष्णुसिन्धोः पय इव खमिवार्धोद्गताग्र्यग्रहोणु स्तोकोद्भिन्नस्वचिह्नः प्रसवमिव मधोरास्यमस्यन्मनांसि प्रातः पूष्णो शुभानि प्रशमयतु शिरः शेखरीभूतमद्रेः पौरस्त्यस्योद्गभस्तिस्तिमिततमतमः कण्डलम् मण्डलम् वः प्रत्युक्तस्तप्तहेमोज्ज्वलरुचिरचलः पद्मरागेन येन ज्यायः किञ्जल्कपुञ्जो यदलिकुलशितेरम्बरेन्दीवरस्य कालव्याळस्य चिह्नम् महिततममहो मूर्ध्निरत्नम् महद्यत् दीप्तांशोः प्रातरव्यात् तदविकिल जगन्मण्डनम् मण्डलम् वः कस्त्राता तारकानाम् पतति तनुरवश्याय बिन्दुर्यथेन्दुः विद्राणादृक्स्मरारेरुरसि मुररिपोः कौस्तुभो नोद्गभस्तिः वह्नेः सापह्नवेव द्युतिरुदयगते यत्र तन्मण्डलम् वः मार्तण्डीयम् पुनीताम् दिवि भुवि च तमाम् सीवमुष्णन्महांसि यत्प्राच्याम् प्राच्यकास्ति प्रभवति च यतः प्राच्य सा बुज्जिहानात्
युद्धं मध्ये यदह्नो भवति ततरुचा येन चोत्पाद्यते गः यत्पर्यायेन लोकानवति च जगतां जीवितं यच्च तद्वः विश्वानुग्राहि विश्वं सृजदपि च रवेर्मण्डलं मुक्तयेस्तु शुष्यन्त्यूढानुकारा मकरवसतयो मारवीनां स्थलीनाम् येनोत्तप्ता स्फुटन्तस्तडिति तिलतुलां यान्त्यगेन्द्रायुगान्ते तच्चण्डां शोरकाण्डत्रिभुवनदहना शङ्कया धामकृच्छ्रात् संहृत्या लोकमात्रं प्रलघु विदधतस्तान्मुदे मण्डलं वः उद्यद्यूद्यानवाप्यां बहुलतमतमः पङ्गपूरं विदार्य प्रोद्भिन्नं पत्रपार्श्वेष्वविरलमरुणच्छायया विस्फुरन्त्या कल्याणानि क्रियाद्वः कमलमिव महन्मण्डलं चण्डभानोः अन्वीतं तृप्तिहेतो रसकृदलिकुलाकारिणा राहुणा यत् चक्षुर्दक्षद्दिशो यन्न तु दहति पुरः पूरयत्येव कामम् नास्तं जुष्टं मरुद्भिर्यदिह नियमिनां यानपात्रं भवाब्धौ यद्वीतश्रान्तिशश्वद्भवदपि जगतां भ्रान्तिमद्भ्रान्तिहन्ति ब्रध्नस्याव्याद्विरुद्धक्रियमथ चकिता धायि तन्मण्डलं वः